वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य माघ शुक्ल द्वितीयायाः सोमवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य जनवरी त्रयोविंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम्। वार्ता संपादकः सामल मोहनः, वार्ता प्रवाचकः अंबालं पार्थसारथिः। अद्यतन वार्ताः। प्रपंचस्तरे संचाल्यमानासु यू नवदश महिलानां क्रिकेट क्रीडास्पर्धासु ह्यः भारतस्य महिला क्रीडागणः श्रीलंका क्रीडागणेन सह क्रीडित्वा सप्त विकेट्स आधिक्येन जितवान् आसीत्। जम्मू काश्मीरस्य दाल सरसः समीपे यासिन नामनः जनः शीताकाले आगम्यमानानां संचार पक्षिणां कृते आहारं प्रदातुं बर्ड फॉरेस्ट रिसॉर्ट संस्थाप्य विशेष ख्यातिं प्राप्तवान्। भारतस्य श्रीराम केएल शिवनेश अशोक इत्येतौ युवकौ गूगल क्लाउड प्रोग्राम मध्ये विद्यमानानि बग्स अभिज्ञाय सूचितवन्तः। इत्यनेन प्रतिस्पंदिता गूगल संस्था एतयोः कृते 18 लक्ष रूप्यकाणां बहुमानं प्रकटितवान् इति। गुजरात राज्यस्य उच्च न्यायालये एकः न्यायाधीशः ह्यः गवाम अक्रमनेतुः एकस्य विचारणं कुर्वन् गवाम मारणं स्थगयामः चेत् भूम्यां विद्यमानाः सर्व समस्याः निवारिताः भवन्ति इत्युक्त्वा तस्मै आजन्म कारागार शिक्षां सूचितवान् आसीत्। भारतस्य पूर्वोपराष्ट्रपतिः श्रीमान् वेंकय्यनायडु महोदयः ह्यः तेलंगाणायाः भाग्यनगरस्य नारसिंगी प्रदेशे तेलुगु संगमं द्वारा संचालिते संक्रांति सम्मेलन कार्यक्रमे मुख्यातिथि रूपेण भागं गृहीत्वा भाषणं कुर्वन् स्टाफ सेलेक्शन कमीशन संस्था परीक्षाः 15 भाषासु संचालयितुं निर्णयं अभिनंदनीयं इत्येवं सूचितवान्। तेलंगाणायाः केसलापुर नागोबा जातरा महोत्सवाः परह्यः रात्रौ मेश्रम वंशजानां महापूजाभिः वैभवेन प्रारब्धाः। एते उत्सवाः अस्य मासस्य 25 दिनांकं यावत् प्रचलन्ति इति। इति वार्ताः। अद्यतनं सुभाषितम्। रत्नाकरः किं कुरुते स्वरत्नैः विंध्याचलः किं करिभिः करोति श्रीखंडखंडैः मलयाचलः किं परोपकाराय सतां विभूतयः। भावः। समुद्रः स्वस्मिन् विद्यमानानि रत्नानि, विंध्याचल पर्वतः स्वस्मिन् विद्यमानान् गजसमूहान्, मलय पर्वतः स्वस्मिन् विद्यमानान् चंदनवृक्षान् च किं कर्तुं शक्नुवन्ति। एते सर्वे अपि सत्पुरुषाणां संपदः एव परेषां उपकाराय भवन्ति इति।